नमस्कार श्रीमद आद्य शंकराचार्यविरचित पांडुरंगाष्टक स्तोत्र आज आपण पूर्ण पाहू महायोगपीठे तटे भीमरथ्या वरम पुंडरी काय दा तो मुनींद्रै समागत परब्रह्मलिङ्गं भजे पाण्डुरङ्गं तडित्वाससं नीलमेघावभासं रमामन्दिरं सुन्दरं चित्प्रकाशं वरं त्विष्टिकायां समन्यस्तपादं परः ब्रह्मलिङ्गं भजे पाण्डुरङ्गम् प्रमाणं भवाब्धेरिदं मामकानां नितम्बः कराभ्यान् धृतो येन तस्मात् विधातुर्वसत्यै धृतो नाभिकोशः परब्रह्मलिङ्गं भजे पाण्डुरङ्गं स्फुरत्कौस्तुभालङ्कृतं कौस्तुभालङ्कृतं कण्ठदेशे श्रियाजुष्टकेयूरकं श्रीनिवासं शिवं शान्तमीड्यं वरल्लोकपालं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं शरच्चन्द्रबिम्बाननैचारुहासं लसत्कुण्डलक्रान्तगण्डस्थलाङ्गम् जपारागबिम्बाधरं कञ्जनेत्रं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं किरीटोज्ज्वलत् सर्वदिक्प्रान्तभागं सुरैरर्षितं दिव्यरत्नैरनघ्यैः त्रिभङ्गाकृतिं बर्हमाल्यावतंसं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् विभुं वेणुनादै चरन्तं दुरन्तं स्वयं लीलया गोपवेश्यन्दधानं गवां वृन्दकानन्दनैचारुहासं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् अजं रुक्मिणिप्राणसञ्जीवनन्तं परन्धामकैवल्यमेकन्तुरीयम् प्रसन्नं प्रपन्नार्तिहं देवदेवं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं स्तवं पाण्डुरङ्गस्य वैपुण्यदै ये पठन्त्येकचित्तेन भक्त्या च नित्यं भवाम्भोनिधिन्तेऽपि तीर्त्वान्तकाले परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् इति श्रीमत् शङ्कराचार्यविरचितं पाण्डुरङ्गाष्टकं स्तोत्रं सम्पूर्णम्